अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ली स्थिते राष्ट्रिय कृषि विज्ञान केन्द्रे 32तमम् अन्ताराष्ट्रियं कृष्यर्थशास्त्रिणां सम्मेलनम् उद्घाटयेत्। सम्मेलने जगतः 75 देशानां प्रतिनिधयः प्रतिभागितां समाचरिष्यन्ति। मैसूर नागर विकास प्राधिकरणेन संजातं कथित भ्रष्टाचारं विरुध्य अद्य प्रभृति भाजपा जेडीएस इति दलयोः मैत्री पदयात्रा ऑगस्ट मासस्य 10 दिनाङ्कं यावत् बेंगलुरुतः मैसूरु स्थलं यावत् आचरिष्यति एषा पदयात्रा। केरल राज्ये भूस्खलनेन प्रभाविते वायनाड स्थले मृतकानां संख्या समेध्य 10,200 सञ्जाता। सेनायाः नेतृत्वे साहाय्योद्धारकार्याणि युद्धस्तरे सन्ति प्रचाल्यमानानि। हिमाचल प्रदेशस्य भूस्खलन प्रभावितेषु क्षेत्रेषु सहायताभियानं सजवमस्ति प्रवर्तमानम्। तत्रैव उत्तराखण्डे साम्प्रतं यावत् भूयोपि 6,000 तीर्थयात्रिणः परित्राताः। वृष्ट्याधिक्येन देशस्य अनेक भागेषु जनजीवनमस्ति महत् दुष्प्रभावितम्। ऋतुविज्ञान विभागेन अद्य मध्यप्रदेश, मध्य महाराष्ट्र, गुजरात, कोङ्कण, गोवा स्थलेषु प्रचण्ड वृष्टिपरा रक्तसञ्चेतना प्रकाशिता। अपि च क्रीडावार्तायां पेरिस ओलम्पिक इति प्रतियोगितायां पदकद्वयम् अर्जितवती मनु भाकरः तृतीयं पदकं प्राप्नुयात् इत्यस्ति आशा। अद्य 25 मीटर पिस्टल इत्येतस्याः स्पर्धायाः अन्त्यां क्रीडां क्रीडिष्यति मनुः। तत्रैव लक्ष्यभेदस्पर्धायां दीपिका कुमारी, भजनकौरः च खेलिष्यतः प्रागुपान्त्यचक्रीयं द्वन्द्वम्। विस्तरेण वार्ताः श्रूयन्ताम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ली स्थिते राष्ट्रिय कृषि विज्ञान केन्द्रे 32तमम् अन्ताराष्ट्रियं कृष्यर्थशास्त्रिणां सम्मेलनम् औपचारिकतया उद्घाटयेत्। जनसमूहं च सम्बोधयेत्। अस्य मासस्य 7 दिनाङ्कं यावत् आयोजयिष्यमाणे एतस्मिन् सम्मेलने जगतः 75 देशानां प्रायः 1,000 कृष्यर्थशास्त्रिणः, शोधार्थिनः अथ कृषिक्षेत्रे विधीयमानैः नवप्रयोगैः सम्बद्धाः युवानः, व्यावसायिनः सम्मिलिताः सन्ति। कृष्यर्थशास्त्रिणाम् एतस्य सम्मेलनस्य विषयः अस्ति सुस्थिरा कृषिः, खाद्यप्रणालीदिशि परिवर्तनम् इति। 65 वर्षानन्तरं भारते आयोज्यमाने अत्र त्रिवार्षिके कृष्यर्थशास्त्रिणां सम्मेलने कृषिक्षेत्रम् अधिकृत्य शोधकर्मणि रताः शोधार्थिनः अपि कृषिसम्बद्धेषु नवायामेषु निजविचारान् प्रकाशयिष्यन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः ऑगस्ट मासस्य 5 दिनाङ्कतः 10 दिनाङ्कं यावत् फिजी, न्यूजीलैंड, तिमोर लेस्ते इति देशत्रयस्य यात्रायां भविष्यति। विदेशमन्त्रालये सचिवः जयदीप मजूमदारः अद्य नवदिल्ल्याम् उक्तवान् यत् भारतस्य राष्ट्रपतेः फिजी, तिमोर लेस्ते इति देशयोः एषा प्रथमा यात्रा भविष्यति। विदेश सचिवः कथितवान् यत् प्रधानमन्त्रिणा एक्ट ईस्ट नीतेः अन्तर्गतं दक्षिण-पूर्वैशिया क्षेत्रे, प्रशान्तक्षेत्रे च भारतेन सविशेषं ध्यानं केन्द्रितमस्ति। अथ त्रयः अपि इमे देशाः भारतस्य एक्ट ईस्ट नीत्यनुगुणं समाहिताः भवन्ति। अवधेयं यत् यात्रायाः प्रथमे चरणे राष्ट्रपतिः फिजीति देशं गमिष्यति। तत्रत्यं राष्ट्रपतिं कटोनिवेरे इत्यमुम् अथ प्रधानमन्त्रिणं सितिवनी राबुका इत्यमुं मेलिष्यति। द्विपक्षीयोपवेशनं च करिष्यति। अत्रान्तरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः फिजी देशस्य संसदपि सम्बोधयिष्यति। राष्ट्रपतेः फिजीति देशे निवसता भारतीयसमुदायेन समं संवादस्य अपि कार्यक्रमः अस्ति। Rashtrapati ji will be first going to Fiji and then to New Zealand and then to Timor-Leste. With both Fiji and Timor-Leste, this would be the first ever visit by the President of India. Therefore, it has special significance. Ever since Prime Minister Shri Narendra Modi enunciated his Act East policy,
The region, Southeast Asia and the Pacific, has been a very special focus for us. So all these three countries fall within our Act East policy. भारतीय जनता पार्टी जेडीएस इति दलाभ्याम् अद्यतः मैसूरुपर्यन्तं मैत्रीपदयात्रायाः आरम्भः अस्ति। इयं पदयात्रा कर्णाटकराज्यस्य मुख्यमन्त्रिणः भ्रष्टाचारस्य आरोपाणां विषये जनान् जागरूकान् विधातुं क्रियते। पदयात्रा BY विजयेन्द्रस्य केन्द्रीयमन्त्रिणः HD कुमारस्वामिनः च नेतृत्वे भविष्यति। पदयात्रायां मैसूरे कथित भूम्यावण्टन भ्रष्टाचारस्य CBI समवाय निरीक्षणेन सह मुख्यमन्त्रिणः सिद्धारमैयायाः पदत्यागस्य याचना अस्ति। लब्धसूचनानुसारं पदयात्रायां प्रतिदिनं 5-6 सहस्रं जनाः सम्मिलिताः भवेयुः इति सम्भाव्यते। प्रधानमन्त्रिणः नरेन्द्रमोदी इत्येतस्य अध्यक्षतायां केन्द्रीयमन्त्रिमण्डलेन 8 तीव्रगामी राष्ट्रिय राजमार्गपरियोजनायाः निर्माणाय अभिस्वीकृतिः प्रदत्ता। केन्द्रीयः सूचना प्रसारणमन्त्री अश्विनी वैष्णवः सूचितवान् यत् एतासां परियोजनानाम् उद्देश्यं लॉजिस्टिक्स् अर्थात् संसाधनदक्षतायाम् इतोपि परिष्करणम् अथ सम्मर्दसमस्यायाम् अल्पतापादनम् अस्ति। पूरे देश में 8 बड़े नेशनल हाईवे के प्रोजेक्ट्स जो कि एक्सेस कंट्रोल्ड एक्सप्रेस वेज हैं, आज कैबिनेट कमेटी ऑन इकोनॉमिक अफेयर्स ने प्रधानमंत्री श्री नरेंद्र मोदी जी की अध्यक्षता में अप्रूव किए हैं। ये प्रोजेक्ट्स 935 किलोमीटर की टोटल लेंथ के हैं और इसमें 50,000 करोड़ रुपए का इन्वेस्टमेंट होगा। कहां कहां पर हमें नए कॉरिडोर्स की, नई कैपेसिटी की जरूरत है, वो ध्यान में रख के ये प्रोजेक्ट्स बनाए गए। विजन 2047 का विशेष ध्यान रख के इन प्रोजेक्ट्स को बनाया गया है। उत्तराखण्डे केदारनाथ धाम यात्रामार्गे निरुद्धानां तीर्थयात्रिणां परित्राणाय सहायताकार्याणि सजवं सञ्चाल्यमानानि सन्ति। साम्प्रतं यावत् 6,000-अधिकं श्रद्धालवः सुरक्षितं ततः परित्राताः। सूचनानुसारम् अधुना अपि तत्र प्रायः भूयोपि 500 श्रद्धालवः निरुद्धाः तु सन्ति, परं ते सुरक्षिताः सन्ति इति अस्ति सन्तोषदा सूचना। तावत् भूस्खलनकारणेन केदारनाथ यात्रा अग्रिमादेशं यावत् स्थगितङ्गता अस्ति। वृष्ट्याधिक्येन देशस्य अनेकभागेषु जनजीवनं महद्दुष्प्रभावितम् अस्ति। ऋतुविज्ञानविभागेन अद्य मध्यप्रदेश, मध्यमहाराष्ट्र, गुजरात, कोङ्कण, गोवा स्थलेषु प्रचण्डवृष्टिपरा रक्तसञ्चेतना प्रकाशिता अस्ति। तत्रैव देशस्य अन्यभागेषु राज्येषु वृष्टेः नारङ्गवर्णीया सञ्चेतना अपि प्रकाशिता अस्ति। हिमाचलप्रदेशे विगत 2 दिवसयोः अतिवर्षाभिः मेघोत्पतनेन लुप्तजनानाम् अन्वेषणाय सहायताभियानं युद्धस्तरे अस्ति। प्रदेशस्य मण्डी, कुल्लू, शिमला जनपदेषु मेघोत्पतनघटनासु 50तोपि अधिकाः लुप्ताः सन्ति। NDRF, SDRF, सेना, वायुसेना, जनपदप्रशासनम् इत्येतेषां दलानि रक्षणाभियाने सन्ति रतानि। अत्रान्तरे मुख्यमन्त्री सुखविन्दरसिंहः शिमलायाः उपरामपुरम् आपत्प्रभावितक्षेत्रे प्राप्तः। मुख्यमन्त्री प्रभावितानां सर्वसम्भवसहायतायाः आश्वासनमपि दत्तवान्। कांग्रेस दलस्य नेता लोकसभायां च नेत्री प्रतिपक्षस्य नेता राहुल गांधी केरलराज्यस्य वायनाड जनपदे जनविरोधं सम्मुखीकृतवान्। राहुल गांधी, प्रियंका गांधी च 2 दिवसीय वायनाड जनपदस्य यात्रायां स्तः। अत्र सञ्जाते भूस्खलन दुर्घटना 200अधिकाः जनाः अकालमृत्युं गताः। राहुल गांधी, प्रियंका गांधी च वायनाड स्थानस्य मुण्डक्कै, पुञ्चीरी, मट्टम ग्रामाणां यात्रां कुरुतः स्मः। एतत्काले केचिद्भिः जनैः तयोः गन्त्री परिवृता। प्रश्नाश्च विहिताः। तत्र तौ स्थानीयनिवसद्भिः अपि अवरुद्धौ। उक्तं च, भोः, तौ कथयतु यद् गन्त्रीम् अवरोधयेताम्। वयमेव ते यैः तस्मै मतदानं कृतं, जयं च प्रापितः। असौ अत्रत्य सांसदः आसीत्। यदि तौ गन्त्रीतः बहिः नागन्तुं पङ्केन च पादयोः मलिनतया यति चिन्ता अस्ति, तर्हि तौ अत्र आगतौ एव किमर्थम्?
अत्र किं द्रष्टुम् आगतौ? अतः प्राक् गान्धी केरलस्य वायनाड जनपदे भूस्खलनस्य घटनाम् ईदृशीं भयङ्करीम् आपदाम् उक्तवान् या हि राज्यस्य कस्मिन्नपि क्षेत्रे अधुना यावत् न दृष्टिं गता। अद्य पेरिस् ओलम्पिक् क्रीडायाः 8मः दिवसः अस्ति। एतस्मिन् क्रीडा महाकुम्भे अद्य मनुभाकरस्य पार्श्वं तृतीयं पदकं विजेतुम् अवसरः अस्ति। मनुभाकरः महिलावर्गे 25 मीटर् एर् पिस्टल् इत्येतां स्पर्धां विजित्य एतस्याम् ओलम्पिक् क्रीडायां पदकत्रयं प्राप्तमिच्छेत् इत्येवं जयकामनया मनुः अद्य अपराह्णे 1:00 एतस्यां प्रतियोगितायाम् अन्त्यां क्रीडां क्रीडिष्यति। अतः प्राक् ह्यः क्रीडिते द्वन्द्वे 10 मीटर् एर् पिस्टल् इत्येतस्य व्यक्तिवर्गे मिश्रितवर्गे च कांस्यपदकद्वयं विजितवती अस्ति। एवं भूता सा हि भारतस्य प्रथमा महिला क्रीडिका अस्ति। भारतस्य बैडमिण्टन् क्रीडकस्य लक्ष्य सेन इत्येतस्य पेरिस् ओलम्पिक् क्रीडायां भद्रतरं प्रदर्शनं प्रवर्तते। लक्ष्यः ओलम्पिक् क्रीडायाः उपान्त्यचक्रे प्राप्तः प्रथमः पुरुषक्रीडकः अस्ति। भारत श्रीलंका दलयोः मध्ये क्रिकेट् क्रीडात्रयस्य एकदिवसीय श्रृङ्खलायाः आरम्भः ह्यः अभवत्। उभयोः मध्ये कोलम्बो प्राङ्गणे प्रथमा क्रीडा समं स्थिता। तत्र श्रीलङ्कादलेन आदौ क्रीडता 30 धावनाङ्काः अर्जिताः। ततः परं भारतेन अपि तावदेव लक्ष्यार्जनं कृतम्। इदानीं द्वितीया स्पर्धा रविवासरे स्यात्। अथापि आगामि द्वन्द्वयोः भारतं श्रृङ्खलां जेतुं यतेत। अपरतः श्रीलङ्का अपि 20-20 स्पर्धायाः पराजये सति अतोपि विजयभावनया क्रीडारणे स्यात्। एतस्मिन् पेरिस् ओलम्पिक् क्रीडा महाकुम्भे ह्यः भारतीय हॉकी क्रीडकदलेन 52 वर्षाणां पश्चात् ऑस्ट्रेलिया दलं पराभूय ऐतिह्यं संसिद्धम्। स्वकीये अन्तिमे दलीये द्वन्द्वे भारतेन 2 अङ्कं विरुध्य 3 अङ्कान्तरालेन अयं विजयः अधिगतः। अतः प्राक् भारतेन 72 तमाब्दे ऑस्ट्रेलिया दलं परास्तम् आसीत्। भारतपक्षतः अभिषेक हरमनप्रीत सिंहाभ्यां क्रीडाद्वन्द्वे गोलकानि कृतवन्तौ। प्रियाः वार्तावली वीक्षकाः, साप्ताहिकस्य वार्तावली इत्येतस्य कार्यक्रमस्य प्रसारणम् अद्य सायं 6:30 भवेत्। एतस्यैव अङ्कस्य च पुनः प्रसारणं श्वः प्रातः 7:30 द्रष्टुं शक्ष्यन्ते भवन्तः। कलेस्तस्य करोति किम्? यदि कश्चित् किमपि नवीनं चिकीर्षति तर्हि स करोतु, किन्तु परम्परानुगुणं करोतु। वेति मन्त्रमुच्चर कदा सुखी भवाम्यहम्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।